సరళ భాష సంస్కృతం సరస భాష సంస్కృతం సరస సరళ మనోజ్ఞ మంగళ దేవ భాష సంస్కృతం మధుర భాష సంస్కృతం మృదుల భాష సంస్కృతం మృదుల మధుర మనోహరామృత తుల్య భాష సంస్కృతం దేవ భాష సంస్కృతం వేద భాష సంస్కృతం భేద భావ వినాశకం ఖలు దివ్య భాష సంస్కృతం ప్రసిత కావ్య మనోజ్ఞ భాషా సంస్కృతం శాస్త్ర భాషా సంస్కృతం శాస్త్ర భాషా సంస్కృతం శాస్త్ర శాస్త్ర ప్రదర్శ భారత రాష్ట్ర భాషా సంస్కృతం ఓం నమో వెంకటేశాయ. సంస్కృతం నేర్చుకుందాం కార్యక్రమానికి స్వాగతం. ఓం నమో వెంకటేశాయ. సంస్కృత మాతృభాష నహీ హై. సంస్కృత 5000 వర్షోం కీ మహోన్నత భారతీయ సభ్యతా కా ప్రతినిధిత్వ కర్తీ హై. इस भाषा को सीखने से शुद्ध उच्चारण, स्पष्ट भावाभिव्यक्ति, ज्ञान और विज्ञान प्राप्त होते हैं. एक सामान्य मानव को महोन्नत बनाने के लिए अपेक्षित सामग्री और शक्ति संस्कृत वाङ्मय में विद्यमान है. तिरुपति में स्थित हमारा राष्ट्रीय संस्कृत विद्यापीठ, संस्कृत भारती के सहयोग से तिरुमल तिरुपति देवस्थानों की श्री वेंकटेश्वर भक्ति चैनल की सहायता से संस्कृत सीखेंगे इस कार्यक्रम को चला रहा है. इस कार्यक्रम के द्वारा हम आपको संपूर्ण संस्कृत सिखाएंगे ऐसा दावा नहीं करते हैं, परंतु हम आपको सुगम द्वार के द्वारा संस्कृत भाषा भवन में प्रवेश कराना चाहते हैं. तो आइए संस्कृत सीखेंगे इस कार्यक्रम में आपका हार्दिक स्वागत करते हैं. ओम नमो वेंकटेशाय. पठामि संस्कृतं नित्यं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् గత భాగంలో నేర్చుకున్న సంస్కృత పాఠాన్ని మరొక్కసారి పునఃస్మరణ చేసుకుందాం. కక్షాయాః ఆరంభే
సుదర్శనః అస్తి. కక్షాయాః ఆరంభే సుదర్శనః అస్తి. శేషాద్రే కక్షాయాః అంతే శేషాద్రిః అస్తి. కక్షాయాః అంతే శేషాద్రిః అస్తి. కక్షాయాః ఆరంభే సుదర్శనః అస్తి. కక్షాయాః ఆరంభే సుదర్శనః అస్తి. దీపే కక్షాయాః అంతే దీపా అస్తి. కక్షాయాః అంతే దీపా అస్తి. ఇప్పుడు ప్రశ్నోత్తర స్పర్ధ వీక్షిద్దాం. అధునా భవంతః ప్రశ్నం పృచ్ఛంతు, అహం ఉత్తరం వదామి. అస్తు. కః పృచ్ఛతి? నాస్తి చేత్ కా పృచ్ఛతి? భారతస్య ప్రథమ ప్రధానమంత్రి కః? భారతస్య ప్రథమ ప్రధానమంత్రి జవహర్లాల్ నెహ్రూ మహోదయః. ఉత్తమం. కః పృచ్ఛతి? హా కణ్వ. భారతస్య అంతే కిం అస్తి? భారతస్య అంతే కన్యాకుమారి అస్తి. కః పృచ్ఛతి? కా పృచ్ఛతి? హా వాగధీశ్వరి. లఘు వయసి కురుక్షేత్రే చక్రవ్యూహస్య భేదనం కః కృతవాన్? లఘు వయసి కురుక్షేత్రే చక్రవ్యూహస్య భేదనం అభిమన్యుః కృతవాన్. ఉత్తమం. కః పృచ్ఛతి? ఆన్ సుబ్రహ్మణ్య. పంచతంత్ర ఇతి గ్రంథస్య రచయితా కః? పంచతంత్ర ఇత్యస్య రచయితా భవతి విష్ణుశర్మ. పంచతంత్ర గ్రంథస్య రచయితా కః? పంచతంత్ర గ్రంథస్య రచయితా భవతి విష్ణుశర్మ. ఉత్తమం. అత్ర కా పృచ్ఛతి? హా శ్రావణి. అష్టాదశ పురాణేషు బృహత్ పురాణం కిం? అష్టాదశ పురాణేషు బృహత్ పురాణం స్కంద పురాణం. ఉత్తమం. కః పృచ్ఛతి? సాయి విజయ. కృష్ణయజుర్వేదే కతి శాఖాః సంతి? కృష్ణయజుర్వేదే అష్టాధిక సహస్ర శాఖాః సంతి. కృష్ణయజుర్వేదే కతి శాఖాః సంతి? కృష్ణయజుర్వేదే అష్టాధిక సహస్ర శాఖాః సంతి. ఉత్తమం. కా పృచ్ఛతి? హా మనస్వితే. కతి శక్తిపీఠాః సంతి? అష్టాదశ శక్తిపీఠాః సంతి. కతి శక్తిపీఠాః సంతి? అష్టాదశ శక్తిపీఠాః సంతి. ఉత్తమం. కః పృచ్ఛతి? హా మణికంఠ. మహాభారతే కతి శ్లోకాః సంతి? మహాభారతే ఏకలక్ష శ్లోకాః సంతి. మహాభారతే కతి శ్లోకాః సంతి? మహాభారతే ఏకలక్ష శ్లోకాః సంతి. ఉత్తమం. హా పునః కః ప్రశ్నం పృచ్ఛతి? హా ప్రదీప. భగవద్గీతాయాం కతి అధ్యాయాః సంతి? భగవద్గీతాయాం అష్టాదశ అధ్యాయాః సంతి. భగవద్గీతాయాం కతి అధ్యాయాః సంతి? భగవద్గీతాయాం అష్టాదశ అధ్యాయాః సంతి. ఉత్తమం. పునః కః పృచ్ఛతి? ఆం వదతు. భగవాన్ శ్రీకృష్ణస్య జననం శ్రీమద్భాగవతే కుత్ర అస్తి? శ్రీకృష్ణస్య జన్మ విషయే భాగవతే దశమస్కందే అస్తి. భగవాన్ శ్రీకృష్ణస్య జన్మ విషయే భాగవతే కుత్ర అస్తి? భగవాన్ శ్రీకృష్ణస్య జన్మ విషయే భాగవతే దశమస్కందే అస్తి. ఉత్తమం. వీక్షించారు కదా ప్రశ్నోత్తర స్పర్ధ. ఇప్పుడు ప్రముఖ ఋషుల పేర్లు చదువుతాం. అహం సప్త ఋషీణాం నామాని వదామి. కశ్యపః. కశ్యపః. అత్రిః. అత్రిః. వశిష్ఠః. వశిష్ఠః. విశ్వామిత్రః. విశ్వామిత్రః. గౌతమః. గౌతమః. జమదగ్నిః. జమదగ్నిః. భరద్వాజః. భరద్వాజః. అభ్యసించారు కదా ప్రముఖ ఋషుల పేర్లు. ఇప్పుడు ఉపాధ్యాయుడు ఒక కథను ప్రారంభిస్తే తరువాత విద్యార్థులు ఒక్కొక్క వాక్యాన్ని చెప్పి పూర్తి చేయడం చూద్దాం. ఏకస్యాః కథాయాః నిర్మాణం కుర్మః.
अहम् एकं वाक्यं वदामि, तदनन्तरं भवन्तः एकैकं वाक्यं योजयित्वा कथायाः निर्माणं कुर्मः। अहम् एकां पङ्क्तिं वदामि, एकः शृगालः अस्ति। तस्य शृगालस्य महती पिपासा बुभुक्षा च अस्ति। उत्तमम्। अतः सः वनं गच्छति। सः भोजनस्य अन्वेषणं करोति। उत्तमम्। इतः ततः गच्छति, अत्र तत्र पश्यति, किन्तु किमपि न प्राप्नोति। इतोपि गच्छति, किमपि न लभते। सः तस्य वामतः पश्यति, दक्षिणतः पश्यति, पुरतः पश्यति, पृष्ठतः पश्यति। सः अन्वेषणं कृत्वा बहु श्रान्तः इतोपि पिपासितः भवति। ओहो, सः शृगालः आहारस्य अन्वेषणं करोति, अतः सः श्रान्तः अस्ति, अधुना पिपासितः अस्ति। उत्तमम्, उत्तमम्। तदा एकां द्राक्षालतां पश्यति। ओहो, शृगालः एकां द्राक्षालतां पश्यति। श्रान्तः शृगालः, पिपासितः शृगालः एकां द्राक्षालतां पश्यति। उत्तमम्। ततः सः किं करोति? तत्र द्राक्षाफलानि पश्यति। ओहो, उत्तमम्। तानि फलानि उपरि सन्ति। तानि फलानि उपरि सन्ति। ओ, उपरि द्राक्षाफलानि सन्ति, नाम लतासु सन्ति। उत्तमम्, उत्तमम्। सः खादितुं न शक्नोति। उत्तमम्। अनुक्षणं तस्य मुखे रसः आगच्छति। उत्तमम्। सः उत्पतति। ओ, फलं खादितुम् उत्पतति। उत्तमम्। सः पुनः पुनः उत्पतति। ओहो, उत्तमम्। तस्य शृगालस्य स्वेदः भवति, श्रान्तः च भवति। उत्तमम्। अन्ते सः द्राक्षाफलं प्राप्नोति, खादति च। ओ, द्राक्षाफलं प्राप्नोति, खादति। उत्तमम्। सः फलं खादित्वा वदति, आम्रं द्राक्षाफलम् इति। ओहो, उत्तमम्। एवम् उक्त्वा धावति। ओहो, उत्तमम्, उत्तमम्। ओहो, तर्हि शृगालः पिपासितः आसीत्, नाम बुभुक्षितः आसीत्, सः अल्पाहारस्य अन्वेषणार्थम् अरण्यं गच्छति, अत्र पश्यति, तत्र पश्यति, सर्वत्र पश्यति, न प्राप्नोति, तस्य स्वेदः भवति। तदा सः एकत्र एकां द्राक्षालतां पश्यति, तत्र द्राक्षाफलानि सन्ति। सत्यं खलु? आम्। सः द्राक्षाफलं खादितुम् उत्पावनं करोति, उत्पतति, सः बहुवारम् उत्पतति। उपरि अस्ति, लतासु अस्ति, द्राक्षाफलानि लतासु अस्ति, अतः सः उत्पतति। ओ, तदनन्तरं प्राप्नोति खलु सः? आम्। तदनन्तरं किं वदति सः? द्राक्षाफलम् आम्लम्। उत्तमम्, उत्तमं। कथा सम्यक् अस्ति। इप्पुडु प्रश्नलु जवाबुलु विन्दाम्। अहम् अधुना प्रश्नं पृच्छामि, भवन्तः उत्तराणि वदन्तु। अस्तु, प्रश्नं पृच्छामि। आम्। वागधीश्वरी, भवती किं पठितुम् इच्छति? अहं संस्कृतं पठितुम् इच्छामि। उत्तमम्। गुरुराजा, भवान् किमर्थं पठति? अहं ज्ञानार्थं पठामि। उत्तमम्। पूजे, अत्र कति छात्राः सन्ति? अत्र 20 छात्राः सन्ति। अत्र कति छात्राः सन्ति? अत्र 20 छात्राः सन्ति। उत्तमम्। सुब्रह्मण्य, भवतः गृहं कुत्र अस्ति? मम गृहं बेङ्गळूरुनगरे अस्ति। तिरुमला तिरुपति देवस्थानं कुत्र अस्ति?
तिरुमला तिरुपति देवस्थानम् आंध्र प्रदेशे अस्ति। वृष्टिः कुतः पतति? वृष्टिः आकाशतः पतति। उत्तमम्। स्तुतिप्रिये, भवती कदा पठति? अहम् नववादने पठामि। भवती कदा अल्पाहारं करोति? अहम् सार्ध अष्टवादने अल्पाहारं करोमि। उत्तमम्। कण्वा, भवान् किमर्थं खादति? अहम् बुभुक्षा निवारणार्थं खादामि। उत्तमम्। मनस्विते, भगवद्गीता कथमस्ति? भगवद्गीता सम्यक् अस्ति। रामायणकथा कथमस्ति? रामायणकथा सम्यक् अस्ति। उत्तमम्। प्रदीप, भवान् किं खादति? अहं भोजनं खादामि। भवान् किं खादति? अहं भोजनं खादामि। ग्रीष्मकाले भवान् किं पिबति? अहं ग्रीष्मकाले तक्रं पिबामि। उत्तमम्। प्रीते, भवती किमर्थं पठति? अहं ज्ञानार्थं पठामि। भवती किमर्थं भगवद्गीतां पठति? अहं मोक्षार्थं पठामि। साई विजय, गंगानदी कुतः आगच्छति? गंगानदी हिमालयतः आगच्छति। भवान् कुतः आगच्छति? अहं तिरुपतितः आगच्छामि। भवतः गृहं कुत्र अस्ति? मम गृहं तिरुपतौ अस्ति। उत्तमम्। श्रावणी, भवत्याः अनुजायाः विवाहः कथम् आसीत्? मम अनुजायाः विवाहः सम्यक् आसीत्। अभिज्ञानशाकुन्तलनाटकं कथमस्ति? अभिज्ञानशाकुन्तलनाटकं सम्यक् अस्ति। मधुरं कथमस्ति? मधुरं सम्यक् अस्ति। भवत्याः आरोग्यं कथमस्ति? मम आरोग्यं सम्यक् अस्ति। उत्तमम्। इप्पुडु रेंडु गणमुल मध्य नामस्मरण क्रीड वीक्षिद्दाम्। नमो नमः। नमो नमः महोदय। क्रीडां क्रीडामः? आम् क्रीडामः। का क्रीडा महोदय? स्मरणशक्ति क्रीडा। क्रीडामः? आम् क्रीडामः। कथं क्रीडामः? वदामि। देशभक्तानां नामानि जानन्ति वा? देशभक्तानां नामानि इतः आरभ्य योजयित्वा गच्छामः। प्रथमः यः वदति तं नाम उक्त्वा द्वितीयं स्वस्य नाम वदतु। आचार्य, उदाहरणार्थं? प्रदर्शयामि। स्वामी विवेकानन्दः एषः वदति, पूजा वदति भगत्सिंहः। विवेकानन्दः भगत्सिंहः एवं क्रमशः योजयित्वा गच्छामः। क्रीडामः? आम् क्रीडामः। आरम्भं कुर्मः? आम् वदतु। डाक्टर् एपीजे अब्दुल् कलाम् महोदयः। उत्तमम्। डाक्टर् एपीजे अब्दुल् कलाम् महोदयः झान्सी लक्ष्मीबाई। उत्तमम्। डाक्टर् एपीजे अब्दुल् कलाम् महोदयः झान्सी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णः। उत्तमम्। एपीजे अब्दुल् कलाम् महोदयः झान्सी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णन् महोदयः लाल् बहदूर् शास्त्री महोदयः। सुन्दरम्। एपीजे अब्दुल् कलाम् महोदयः झान्सी राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णमहोदयः लाल् बहदूर् शास्त्री महोदयः अल्लूरि सीतारामराजु महोदयः। उत्तमम्। डाक्टर् एपीजे अब्दुल् कलाम् महोदयः झान्सी राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णमहोदयः लाल् बहदूर् शास्त्री महोदयः अल्लूरि सीतारामराजु महोदयः राणी चन्नम्मा। डाक्टर् अब्दुल् कलाम् महोदयः झान्सी राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णन् महोदयः लाल् बहदूर् शास्त्री महोदयः अल्लूरि सीतारामराजु महोदयः राणी चन्नम्मा
स्वामी विवेकानंदः उत्तमम् डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णन महोदयः लाल बहादुर शास्त्री महोदयः अल्लूर सीतारामराज महोदयः राणी चन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी राणी लक्ष्मीबाई सर्वपल्ली राधाकृष्ण महोदयः शास्त्री महोदयः लाल बहादुर शास्त्री महोदयः अल्लूर सीतारामराजु महोदयः राणी चन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी महोदयः जवाहरलाल नेहरू महोदयः उत्तमम् डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी लक्ष्मीबाई सर्वेपल्ली राधाकृष्णन महोदयः लाल बहादुर शास्त्री महोदयः अल्लूर सीतारामराजु महोदयः राणी चन्नम्मा स्वामी विवेकानंद छत्रपति शिवाजी जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोस डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्ण महोदयः लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु राणी चेन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी महोदयः जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोस महोदयः भगत सिंहः डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी लक्ष्मीबाई सर्वेपल्ली राधाकृष्ण महोदयः लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु महोदयः राणी चेन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोस महोदयः भगत सिंहः महात्मा गांधी महोदयः उत्तमम् डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी लक्ष्मीबाई सर्वेपल्ली राधाकृष्ण लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु महोदयः राणी चेन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोसः भगत सिंहः महात्मा गांधी चंद्रशेखर आजाद डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्ण महोदयः लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु महोदयः राणी चेन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोसः भगत सिंहः महात्मा गांधी चंद्रशेखर आजाद महोदयः श्रीकृष्णदेवरायः उत्तमम् डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी राणी लक्ष्मीबाई सर्वपल्ली राधाकृष्णन महोदयः लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु महोदयः कित्तूर राणी चेन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी महोदयः जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोस महोदयः भगत सिंहः महात्मा गांधी महोदयः चंद्रशेखर आजाद महोदयः श्रीकृष्णदेवराय महोदयः मरुतनायकः मरुतनायकः उत्तमम् डॉक्टर एपीजे अब्दुल कलाम महोदयः झांसी लक्ष्मीबाई सर्वेपल्ली राधाकृष्ण महोदयः लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु महोदयः राणी चन्नम्मा स्वामी विवेकानंद महोदयः छत्रपति शिवाजी जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोस महोदयः भगत सिंह महोदयः महात्मा गांधी महोदयः चंद्रशेखर आजाद महोदयः कृष्णदेवराय महोदयः मरुतनायकः बकिम चंद्र चटर्जी महोदयः डॉक्टर एपीजे अब्दुल कलाम महोदयः राणी लक्ष्मीबाई सर्वेपल्ली राधाकृष्ण महोदयः लाल बहादुर शास्त्री महोदयः अल्लूरी सीतारामराजु महोदयः चेन्नम्मा स्वामी विवेकानंदः छत्रपति शिवाजी महोदयः जवाहरलाल नेहरू महोदयः सुभाष चंद्र बोस महोदयः भगत सिंह महोदयः गांधी महोदयः चंद्रशेखर आजाद महोदयः कृष्णदेवरायः मरुतनायक महोदयः पंकिन चंद्र चटर्जी महोदयः अंबेडकर महोदयः उत्तमम् వీక్షించారు కదా
రెండు గణముల మధ్య నామస్మరణ క్రీడ. సర్వే భవంతు సుఖినః, సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిద్ దుఃఖ భాగ్ భవేత్, మా కశ్చిద్ దుఃఖ భాగ్ భవేత్. ఓం శాంతి శాంతి శాంతిః, ఓం శాంతి శాంతి శాంతిః. మహాత్మా గాంధీ మహోదయస్య జన్మ నవషష్ట్యధిక అష్టాదశశతమే వర్షే అభవత్. మహాత్మా గాంధీ మహోదయస్య జన్మ నవషష్ట్యధిక అష్టాదశశతమే వర్షే అభవత్. కర్ణకాశ సంస్కృతం